रत्नसामान्यपद्धतिः पंचदशी उदर्चिषस्ते रङ्गेन्द्रपादावनिबहिर्मणीन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन् उदर्चिषस्ते रङ्गेन्द्रपादावनिबहिर्मणीन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन् विदेहि शौरेर्मणिपादुके त्वं विपद्यमाने मयि रश्मिजालैः आसीदतामन्तककिङ्कराणां वित्रासनान्वेत्रलता विशेषान् मुकुन्दपादावनिमध्यनाड्या मूर्धन्यया निष्पततो मुमुक्षोः आब्रह्मलोकादवलम्बनार्थं रत्नानि ते रश्मिगणं सृजन्ति असूर्यभेद्यां रजनीं प्रजानाम् आलोकमात्रेण निवारयन्ति अमोघवृत्तिर्मणिपादरक्षे मुरद्विषो मूर्तिमती दया त्वं रङ्गेशपादावनितावकानां रत्नोपलानां द्युतयः स्फुरन्ति श्रेयःफलानां श्रुतिवल्लरीणाम् उपग्नशाखा इव निर्व्यपायाः कस्यापि पुंसः कनकापगायाः पुण्ये सलीलं पुलिने शयाळोः समीपवृत्तिर्मणिपादुके त्वं संवाहयन्तीव पदं करैस्वैः दिदृक्षमाणस्य परं निधानं स्नेहान्विते योगदशाविशेषे संवित्प्रदीपं मणिपादरक्षे सन्दुक्षयन्तीव मरीचयस्ते समाधिभाजां तनुते त्वदीया रङ्गेशपादावनिरत्नपङ्क्तिः स्थानं प्रयातुं तमसः परं तत् प्रदीपकृत्यं प्रभया महत्या बध्नासि रङ्गेश्वरपादरक्षे मन्ये यथार्हं मणिरश्मिजालैः सेवानतानां त्रिदशेश्वराणां शेषापटीं शेखरसन्निकृष्टा भजन्ति रङ्गेश्वरपादरक्षे प्रकल्पयन्तो विविधान् पुमर्थान् उदर्चिषश्चिन्तयतां जनानां चिन्तामणित्वं मणयस्त्वदीयाः नाथस्य दत्ते नदराजकन्या पातुं शुभान् पादनखेन्दुरश्मीन् मणिप्रभाभिः प्रतिपन्नपक्षां लीलाचकोरीमिव पादुके त्वां जनस्य रङ्गेश्वरपादुके त्वं जातानुकम्पा जनयस्य यत्नात् आकृष्य दूरान् मणिरश्मिजालैः अनन्यलक्ष्याणि विलोचनानि रङ्गेशपादावनितावकीनैः स्पृष्टाः कदाचिन्मणिरश्मिपाशैः कालस्य घोरं न भजन्ति भूयः कारागृहान्तेषु कषाभिघातं रत्नानि रङ्गेश्वरपादरक्षे त्वदाश्रितान्यप्रतिगैर्मयूखैः आसेदुषीणां श्रुतिसुन्दरीणां वितन्वते वर्णनिचोळलक्ष्मीम् निद्रारसप्रणयिनो मणिपादरक्षे रङ्गेश्वरस्य सविधं प्रतिपद्यमाना शय्याफणीन्द्रमभितो भवती विधत्ते रत्नांशुभिर्यमनिकामिव दर्शनीयां सद्यस्त्वदुद्ग्रहदशानमिताकृतीनां स्रस्तां शुकं निजरुचा मणिपादुके त्वं पद्मासहायपरिवारविलासिनीनां पट्टां शुकैरिव पयोदरमावृणोषि देवस्य रङ्गवसतेः पुरतः प्रवृत्तैः उद्धूतविश्वतिमिरां मणिरश्मिजालैः मन्ये मदीयहृदयायतनप्रवेश माङ्गल्यदीपकणिकां मणिपादुके त्वाम् आकीर्णरत्ननिकरां मणिपादुके त्वां रङ्गेश्वरस्य ललितां विपणिं प्रतीमः यत्संश्रयेण भवति स्थिरभक्तिमूल्यं कैवल्यमत्र जगतां क्रयविक्रयार्हं यन्तुं क्षमं भगवतो जगदीश्वरत्वं वज्राङ्कुशध्वजसरोरुहचक्रचिह्नम् आश्लिष्य निर्भररुचिं मणिपादुके त्वाम् आसीदनाभरणसुन्दरमङ्घ्रिपद्मम्
रत्नप्रभापटलचक्रमनोहरा त्वं पद्मारुणं पदमिदं त्वयि रङ्गभर्तुः मन्ये तदेतदुभयं मणिपादरक्षे चक्राब्जमण्डलमकिञ्चन रक्षणार्हं त्रासात् स्वयं प्रणमतां धनुजेश्वराणां सङ्ख्येवलूनशिरसामपि मौलिरत्नैः अयोजयत्यनुकलं मणिपादुके त्वां सैरन्द्रिकेव मुरवैरिकृपाणधारा आस्कन्दनानि विबुधेन्द्रशिखामणीनां त्वामाश्रितान्यसुरसूदनपादरक्षे रत्नानि ते स्तुतिसुवर्णपरीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनां पादावनिप्रणयिनां प्रतिपादितार्थां क्रीडासरोजमिव शौरिपदं वहन्तीं प्रत्युक्तरत्ननिकरप्रतिपन्नशोभां पश्यामि रोहणगिरेरधिदेवतां त्वां यामेव रत्नकिरणैर्मणिपादरक्षे चूडापदे तनुभृतां भवती विधत्ते शक्रादिदैवतशिखामणिराज्यमानैः तामेव ते प्रकटयन्ति पदैरभिज्ञां रत्नाङ्कुरैरविरला मणिपादरक्षे पाकोन्मुखैः परिगता पुरुषार्थसस्यैः देवेन रङ्गपतिना जगतां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वं निर्धूतमोहीतिमिरास्तव रत्नदीपैः निर्धूतमोहतिमिरास्तव रत्नदीपैः निर्विश्यमानविभवं नदराजपुत्र्या प्रत्यक्षयन्ति निगमान्तनिगूढमर्थं पादावनि त्वयि निवेशितभावमन्धाः रत्नोपलप्रकरसम्भव एष दूरात् रङ्गाधिराजचरणावनितावकीनः आर्द्रापराधपरिखिन्नधियां प्रजानाम् आश्वासनार्थैव भाति करप्रसारः व्यामुह्यतो विषयीबालमृगान्मदीयान् संसारघर्मजनितासु मरीचिकासु पादावनिप्रगुणरत्नमयूखजालैः आकृष्य विश्रमय केशवकान्तिसिन्धौ अन्तर्निधाय मुनिभिः परिरक्ष्यमाणाम् आत्मीयरश्मिगुणितां मणिपादरक्षे रङ्गेशपादकमलप्रतिपन्नमुद्रां निवीमवैमि भवतीं निगमान्तवाचाम् रामस्य रङ्गवसतेश्चरणानुषङ्गात् काष्ठां गतां भुवनपावनतां दधाना पादावनिप्रचुररत्नशिला निबद्धा संसारसन्तरणसेतुरसि प्रजानां दिविषन्मकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाशः दिविरङ्गपतेर्महोत्सवार्थं वितता वन्दनमालिकेव भाति प्रभवन्ति दवीयसां स्वभावात् तव रत्नानि मुकुन्दपादरक्षे अयसामिव हन्तलोहकान्ताः कठिनानां मनसां विकर्षणाय परिपश्यति देवि रङ्गनाथे रहसि त्वं सविधे निविश्य लक्ष्म्याः परिपुष्यसि रत्नदामभिस्वैः अनसूयेव मनोज्ञमङ्गरागम् तव रत्नकरार्पितं नवीनां परिगृह्य स्थिरमं शुकं मनोज्ञं जरदं शुकवत्सुखेन देहं कृतिनः केशवपादुके त्यजन्ति अभितो मणिपादुके निबद्धैः कृतसंस्कारविशेषमात्मरत्नैः कुरुते भवती पदं मुरारेः कठिनेऽस्मिन् हृदि मे निवेशयोग्यं निजरत्नकराञ्जलैर्मदीयान् अपराधानवधूय दत्तसाम्या रमया सहितस्य रङ्गभर्तुः पदयोरर्पय पादुके स्वयं मा
लक्ष्मीजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके विश्वलोचनविहङ्गहारिणी वागुरेव वितता विराजसे मानसाम्बुजविकासहेतुभिः सेविता मणिगणैः प्रभाकरैः पादुके वहसि सद्भिराश्रिता देवि विष्णुपदसम्पदं नवा अधिशैतपणेश्वरस्य शौरेः स्वयमधिरूढपदोपधानपार्श्वा मणिवलयजुषाकरेण मन्दं स्पृशसि पदावनिपादयोर्युगं तत् भवत्यन्ते त्वां प्रणतस्य जन्तोः तदोकोग्रज्वलनं त्वत्प्रकाशैः यतो नाड्या मध्यमया विनिर्यन् गतिं विन्देत् केशवपादरक्षे अशिथिलपरिणद्धा रश्मिजालैर्मणीनां दुरधिगमतमं नः पारमारोपयन्ती कमलनयनमाद्यं कर्णधारं ददाना भवसि भवपयोदेः पादुके पोतपात्री मणिगणकिरणैस्ते कल्पिते गुल्मभेदे मृगयुरिव कुरङ्गीं त्वां पुरस्कृत्य भव्या हरति चरणरक्षे भक्तिपाशावरुद्धं हृदयहरिणयूथं प्राणिनां रङ्गनाथः परिचितपदमूला पादुके रङ्गिणस्त्वं प्रभवति भुजमध्ये कौस्तुभोऽयं तथापि भवति वृषमधस्तात् तेजसा भव्यभूम्ना शलभितदुरितानां तावकानां मणीनां कल्पश्रेणीदिनपरिणतौ जन्तुजाले प्रसुप्ते विश्वव्याप्ते जगति तमसा पादुके तादृशेन स्त्यादालोकैस्तव मणिगणैर्वासगेहप्रदीपाः सम्पद्यन्ते सह कमलया जागरूकस्य यूनः श्रीरङ्गेन्द्रोश्चरणकमलद्वन्द्वसेवावलेपात् आरूढायां त्वयि भुजामानतान् मौलिभागान् तेषां चूडामणिभिरनगैः तावकानां मणीनां केशाकेशि प्रभवति मितस्त्रासलेशोज्जितानाम् तद्रत्नोपलरश्मिपञ्चरत तनुत्राणं स्थिरं बिभ्रतः मातर्माधवपादुकेन तु पुनर्हस्तैः स्पृशन्त्याकुलैः दूरोत्सिक्तदुराड्यजिह्मगबिलद्वाः पालकोपानल ज्वालामित्रकठोरवेत्रलतिका दत्तार्धचन्द्रं वपुः संवर्तोदितसूर्यकोटिसदृशीं रङ्गेशपादावनी प्रस्तौषि प्रतियत्नरत्ननिकरज्योतिश्चटामुद्भटां तन्मन्ये तदनन्यसूरिपरिषन्मध्ये निवेशायनः तादृग्वासरसेऽपि भेत्तुमचिरादस्माकमन्धं तमः सलीलं विन्यस्य त्वयि चरणरक्षे निजपदं यदृच्छान्निष्क्रान्ते विहरति हरौ रङ्गरसिके दिशासौधानष्टौ जनयसि तदा निर्भरमिलन् मणिच्छाया माया घनघटितकेतुव्यतिकरान् महार्घैराश्लिष्टां मणिभिरवधूतद्युमणिभिः कथञ्चित् क्षेत्रज्ञैः अधिगतपदामम्ब भवतीं मुकुन्देन त्रातुं पदकमलमूले विनिहितां निराबाधां मन्ये निधिमनघवाचां निरवधिं तापत्रयं निरुन्धे पचति कषायान् विशोषयति पङ्कम् तेजस्त्रितयमिदं ते शङ्के रङ्गेन्द्रपादुके निजतेजः तापत्रयं निरुन्धे पचति कषायान् विशोषयति पङ्कं तेजस्त्रितयमिदं ते शङ्के रङ्गेन्द्रपादुके तेजः इति श्रीपादुकासहस्रे रत्नसामान्यपद्धतिः 15